गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुरेव परं ब्रह्मा तस्मै श्री गुरवीन् नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येना तस्मै श्री गुरवे नमः नारायणसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा अन्तर्यश्च तिमिरं ज्योतिर्मयम् शाश्वतं स्थानं प्राप्य विराजते विनमताम् अज्ञानमुन्मूलयन् पश्यन् विश्वमपीदमुल्लसति यो विश्वस्य पारे परः तस्मै श्रीरमणाय लोकगुरवे शोकस्य हन्त्रे नमः तस्मै श्रीरमणाय लोकगुरवे शोकस्य हन्त्रे नमः